कृष्णयजुर्वेद तैतिरीय संहितायां द्वितीय कांडे प्रथम प्रश्न प्रारंभ। वायव्यग्रश्वेतमालभेदभूतिकामो वायुर्वैक्षेविष्ठा देवता वायुमेव स्वेन भागधे येनोपधावैनं भूतिङ्गमयति भवत्येवादिक्षिप्रा देवतेत्याहुस्सैनमीश्वरा प्रदः इत्येतमेव सन्दं वायवे नियत्वदालभेदनियुद्वा अस्य तदृत एव भूतिमुपैत्यप्रदाय भवत्येव वायवे नियत्वदालभेदग्रामकामो वायुर्वा प्रजानस्योतानि नीयते वायुमेव नियुक्तम् अग्रस्वेन भागधे येनोपधावति स एवास्मै प्रजानस्योतानि यच्छति ग्राम्येव भवति नियुत्वदे भवति ध्रुवा एवास्मानपगाः करोति वायवे नियुत्वद आलभेत प्रजाकामप्राणो वै वायुरपानो नियुत्प्राणापानो खलु वा एतस्य प्रजाया अपक्रामतोयोलम् प्रजायैषम् प्रजान्न विन्दते वायुमेव नियुक्तन्दग्रस्वेन भागते येनोपधावति स एवास्मै प्राणापानाभ्याम् प्रजाम् प्रजनयति विन्दते प्रजाम् वायवे नियुत्वदालभेदज्योगामयावी प्राणो वै वायुरपानो नियुत्प्राणापानो खलु वा एतस्मादपक्रामतो यस्य ज्योगामयति वायुमेव नियुत्वन्दग्रस्वेन भागते येनोपधावति स एवास्मिन् प्राणापानो दधा त्रिजगदीता सद्भवति जीवत्येव प्रजापतिर्वाजमेकहासीत् सोगामयत प्रजाः पशून् सृजेयेति स आत्मनोपपामदक्षि दत्तामग्नो प्रागृह्णातरोजस्तो वरः समपत्तग्रस्वायी देवता या आलभत ततो वै स प्रजाः पशून सृजदयः प्रजाकामः पशुकामः स्यात् एदम् प्राजापत्यमजन्तो परमालभेद प्रजापतिमेव स्वेन भागधे येनोपधावति स एवास्मै प्रजाम् पशून् ृणस्तत्पुरुषाणागुम् रोपण्यत्तो परस्तरश्वान्यदन्यतो दन्तद्यवान्यदव्या इव शभास्तदवेनान्यदजस्तदजानामेतावन्तो वै ग्राम्याः पशवस्तान् रूपेणैवावरुन्धे सोमाकोष्टम् त्रैतमालभेदपशुकामोत्तौ वाजायैस्तनौनानैव त्वावभिजाये देवोर्जम् पुष्टिम् तृतीयः सोमापूषणावेव स्वेन भागधे येनोपधावति तावेवास्मै सोमो वैरे दोधाः पूषा पशूनाम् प्रजनयिता सोम एवास्मैरे तो दधाति पूषा पशून् प्रजनयत्यौदुम्बरो योपो भवत्योर्क्वा उदुम्बर ऊर्पशव ऊर्जैवास्माहूर्जम् पशूनवरुन्धे प्रजासृजतरास्मात् सृष्टाः पराजीरा इन्ता वरुणमगच्छन्तान्वैताः पुनरयाचतास्मै न पुनरदात्सोऽब्रवीत्परम् वृणेष्वाथमे पुनर्देही ददासाम् वरमालभत स कृष्ण एकशितिपादभवत्यो वरुणगृहीतः स्यात् स एतम् वारुणम् कृष्णमेकशितिपादमालभेत वरुणमेव स्वेन भागधे येनोपधावति स एवैनम् वरुणपाशान्मुञ्चति कृष्ण एकशितिपाद्भवति वारुणा शेष देवतया समृद्धे सुर्भाणरासुरस्सोऽन्तमसा विद्यत्तस्मै देवा प्रायश्चित्यमै छन्दस्य प्रथमन्तमोपाघ्नम् साक्ष्णाविरभवत्यद्वितीयमूसावल्कुनीय तृतीयमूसावलक्षीयदद्यस्तादपाकृन्तम् साविर्वशा समभवत्ते देवा अब्रवन् देवमसुर्वादेवोऽसमभोक्तस्मा इममालप्स्यामः इत्यथ वै दर्श्यल्पा पृथिव्या शीतजा तापोषधयस्तामविम् वशामादित्ये मायालभन्ततो वा अप्रथत पृथिव्यजायन्तौषधयो यः कामयेदप्रथेय पशुभिः प्रप्रजया जायेयेत स एतामविम् वशामादित्येभ्यः कामायालभेतादित्यानेव कामग्रस्वेन भागधे येनोपधावति एवैनम् प्रथयन्ति पशुभिः प्रप्रजया जनेन्द्रामादित्यानव्यरोच तदस्मै देवाः प्रायश्चित्यमैच्छन्तस्मा एतामलोहा आलभन्ताग्नेयीम् कृष्णग्रीवीकम् सगुहितामेन्द्रीकश्वेताम्ब
ब्रह्मारहस्पत्याम् दाभिरेवास्मिन्द्रचमदधर्यो ब्रह्मकृतकामः स्यात् तस्मा एता मरुहा आलभेताग्नेयीन्द्रश्नग्रीवीगुणसंहितामैन्द्रियगश्वेताम्बारहस्पत्यामेता एव देवता स्वेर्भागधे येनोपधावतिस्मिन् ब्रह्मवर्चसं दधति ब्रह्मवर्चस्येव भवति वसन्ता प्रातराग्नेयीम् कृष्णग्रीवीमालभेदग्रीष्मे मध्यन्दिने मैन्द्रियगुं शरद्यपराह्णे श्वेताम्बारहस्पत्यां त्रीणि वा आदित्यस्य तेजागुंसि वसन्ता प्रातर्ग्रीष्मे मध्यन्दिने शरद्यपराह्णे यावन्त्येव तेजागुंसान्येवावरुन्धे संवत्सरं पर्यालभ्यन्ते संवत्सरो वै ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मै ब्रह्मवर्चसं प्रयच्छति ब्रह्मवर्चस्येव भवति गर्भिणयो भवन्तीन्द्रियं वै गर्भ इन्द्रियमेवास्मिन् ददति सारस्वतीं वेशीमालभेदीश्वरो वाचो वदितो समवाचं वदेत्वाक्वै सरस्वती सरस्वतीमेव स्वेन भागधे येनोपधावति श्रीवास्मिन् वाचं दधाति प्रवदिता वाचो भवत्यपन्मददे भवति तस्मान्मनुष्याः सर्वान् वाचं वदन्त्याज्ञेयं कृष्णग्रीवमालभेद सौम्यं पञ्चोगामया यज्ञं वा एतस्य शरीरं गच्छति सोमगौरसौरस्योगामयच्छेवास्य शरीरं निष्क्रीणादि सोमात्रसमुदये जीता सुद्भवति जीवत्येव सौम्यं वप्रमालभेदाज्ञेयं कृष्णग्रीवं प्रजाकामः सोमो वैरे दोधाग्निः प्रजानां प्रजनयिता सोम एवास्मैरे दोदधाग्निः प्रजां प्रजनयति विन्दते प्रजामाग्नेयं कृष्णग्रीवमालभेद सौम्यं वप्रियो ब्राह्मणो विद्यामनोच्छिनविरोचेदयताग्नेयो भवति तेज एवास्मिन् तेन ददाति यत् सौम्यो ब्रह्मवत्सन्देन कृष्णग्रीवः ज्ञेयो भवति तम एवास्मादुपहन्ति श्वेतो भवति ऋजमेवास्मिन् ददाति पप्रः सौम्यो भवति ब्रह्मवक्षसमेवास्मिन् विशं दधात्याज्ञेयं कृष्णग्रीवमालभेद सौम्यं वप्रमाज्ञेयं कृष्णग्रीवं पुरोधायागस्पर्धमानाज्ञेयो वै ब्राह्मणः सौम्यो राजन्योभिदः सौम्यमाज्ञेयो भवतस्तेजसैव ब्रह्मणो भयतो राष्ट्रं परिगृह्णात्य कथा समावृङ्क्ते पुर एनं दधते देवासुरा एषु लोकेष्वस्पर्धन्त स एतम् विष्णुर्वामनमवश्यत्तग्रस्वायी देवताया आलभत कतो वै स इमान् लोकानभ्यजयद्वैष्णवं वामनमालभेदस्पर्धमानो विष्णुरेव भूत्वेमान् लोकानभ्यजयति विषम आलभेद विषमा इमहिले लोकाः समृद्ध्या इन्द्राय मञ्जुमते मनस्वते ललामं प्राशृङ्गमालभेद सङ्ग्रामे संयत्त इन्द्रियेण वै मञ्जुना मनसा सङ्ग्रामं जयतेन्द्रमेव मञ्जुमन्तं मनस्वन्तग्रस्वेन भागधे ेनोपधावति स एवास्मिन्निन्द्रियं मन्यं मनो दधाति चैतकं सङ्ग्रामिन्द्राय मरुत्वदे वृष्णिसक्तमालभेदकामगामहिन्द्रमेव मरुत्वं तक्रस्वेन भागधेयेनोपधावति स एवास्मै स जातान् प्रयच्छति ग्राम्येव भवति दृशभस्तेनैन्द्रो यत्पृष्ट्यस्तेन मारुतः समृद्धे पश्चात्पृष्ट्यसक्त्वा भवति पश्चादन्वसायिनीमेवास्मै शङ्करोति सौम्यं वक्रमालभेदान्नकामः सौम्यं वान्नभू सोममेव स्वेन भागधेयेनोपधावति स एव स्मान्नं प्रयच्छत्यन्नाद एव भवति वक्रभवत्येतत्त्वान्नस्य रूपकं समृद्धे सौम्यं वक्रमालभेदयमलगो राज्याय सन्दगो राज्यन्नोपनमे सौम्यं वै राज्यगोसामेवस्वेनोपधावति स एवास्मै राज्यं प्रयच्छत्यु वै नगो राज्यन्नमति वक्रभवत्येतत्त्वै सोमस्य रूपकं समृद्ध्या इन्द्राय रुद्रतुले ललामं प्राशृङ्गमालभेदकृतश्रीः प्रतिष्ठागामः पात्मानमेव वृत्रं देत्वा प्रतिष्ठां गच्छतीन्द्रायाभिमादिग्ने ललामं प्रासृङ्गमानभेदपात्मना गृहीतः स्यात् पात्मा वा अभिमातिन्द्रमेवाभिमातेन कस्वेन भागधेयेनोपधावति स एवास्मात् पात्मानमभिमातिं प्रणुदत इन्द्राय वचने ललामं प्रासृङ्गमालभेदयमलगो राज्याय सन्तकं राज्यन्नोपनमेदिन्द्रमेव वज्रनक्स्वेन भागधेयेनोपधावति स एवास्मै वज्रं प्रयच्छति स एनं वज्रभोच्चायन्द्रवेन गो राज्य ललामः प्राशृङ्गो भवत्येतद्वै वज्रस्य रूपकं समृद्धि सर्वादित्योऽनुव्यरोचतस्मै देवाः प्रायश्चित्यमयच्छन्तस्मा एतान् दशर्षभामालभन्ततैवास्मिन् भागधेयेनोपधावति स एवास्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चस्येव भवति वसन्तात् प्रातस्त्रीन्नलामानालभेद ग्रीष्मे मध्यन्दिनेत्रीन् श्रीपृष्ठान् शरद्यपराह्नेत्रीन् श्रीवारान् त्रीणि वा
आदित्यस्य तेजागुंसि वसन्ता प्रातर्ग्रीष्मे मध्यन्दिने शरद्यपराह्ने यावञ्चेव तेजागुंसि तान्येवावरुन्धे त्रयश्रया लभ्यन्तेऽपि पूर्वमेवास्मिन् तेजो दधातु संवत्सरम् भर्या लभ्यन्ते संवत्सर वै ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मै ब्रह्मवर्चसम् प्रयच्छति ब्रह्मवर्चस्येव भवति संवत्सरस्य पुरस्ता प्राजापत्यम् कृत्रमालभेद प्रजापतिः सर्वा देवता देवतास्वेव प्रतिष्ठति यदि विधीयाद्दुश्चर्मा भविष्यामि च सोमा पौष्णग्रश्याममालभेद सौम्यो वै देवतया पुरुषः पौष्णाः पशवस्वैवास्मै देवतया पशुस्तजङ्करोधुश्चर्मा भवति देवाश्चवैमश्चास्मिन् लोके स्पर्धन् दशयमो देवानामिन्द्रियम् वीर्यमयव ददद्यमस्य मत्वन्दे देवामन्यन्द इमो वा इदमभूत्यद्वयग्स्मै कृते प्रजापतिमबाधावन् स एतो प्रजापतिरात्मनोक्षरसो निरमिते देवावीष्णामालभन्धैन्द्रमुक्षाणन्तम् वरुणेनैव ग्राहयित्वा विष्णुना यज्ञेन प्राणगन्धरीन्द्रेणैवास्येन्द्रियमवृन्दतयो प्रादुर्यवान् स्यात् स स्पर्धमानो वैष्णावरुणे मशामालभेन्द्रमुक्षाणम् वरुणेनैव प्रादुर्यम् ग्राहयित्वा विष्णुना यज्ञेन प्रणुदलैन्द्रेणैवास्येन्द्रियम् वृङ्गे भवत्यात्मनापरास्य प्रादुर्यो भवतीन्द्र वृत्रमहन्तम् वृत्रोषोडशभिर्भोगेनस्य वृत्रस्य शीर्षतो गा भवदा चिन्ता वै देश्यो भवन्तासामृषभो जगनेनो दैत्यमिन्द्रो जायत्सोमन्यतयो वा इममालभेदमुच्छेदास्मात्मन इति सः ज्ञेयम् कृष्णग्रीवमालभदैन्द्रमृषभङ्गस्यार्जरेव स्वेन भागधेयेनोपसृतषोडशधा वृत्रस्य भोगानप्यदा दैन्द्रेणेन्द्रियमात्मन्न धत्तये पाप्मना गृहस्यात् सः ज्ञेयम् कृष्णग्रीवमालभेदैन्द्रमृषभमृत्यदेवास्य स्वेन भागधेयेनोपसृत पाप्मानमपि धत्तेन्द्रेणेन्द्रियमात्मन् धत्ते मुच्यते पाप्मनोभवत्येवद्यावापृथिव्याम्भेदमालभेदोगवरुत्वनयोरिवाशोप्रदिष्ठितोगवरुत्वोद्यावा पृथिवी एव स्वेन भागधेयेनोपधावधिते पृष्ठाङ्गमेरप्रत्येव तिष्ठति परिहारिणी भवति परिहारी एतस्य राष्ट्रम् योद्योगपरुद्ध समृद्धि वायुव्यम् वत्समालभेदवायुर्वानयोर्वत्स इमे वा एतस्मै लोका अपशुष्काविडपशुष्का देशद्योगपरुत्वो वायुमेव स्वेन भागधेयेनोपधावति स एवास्मा इमान् लोकानुविसम्प्रदापयति प्रास्मा इमे लोकास्नुवन्ति बन्ध्यत्वेनम् विडुपतिष्ठते पशुरासीत्वम् दृष्टम् प्रति सङ्गृह्यो दक्षिदत्तगो सहस्रम् पशवो नोदायन् सोन्नतोपवद्यः पशुकामस्यास्य एतमैन्द्रमुन्नतमालभेदेन्द्रमेव स्वेन भागधेयेनोपधावति स एवास्मै पशून् प्रयच्छति पशुमानेव भवत्युन्नतो भवति सहस्री वा एषा लक्ष्मी उन्नतो लक्ष्मीव पशूनवरुन्धे या सहस्रम् पशून् प्राप्नुयादतवैष्णवम् वा मनमालभे ैतस्मिन्वैतत्सहस्रमध्यतिष्ठत्तस्मादेश वा मनः समेषितः पशुभ्य एव प्रजादेभ्यः प्रतिष्ठान्दधादिकोरहत सहस्रम् पशून् प्राप्तविद्याहुरो रात्राण्येव सहस्रकम् सम्पाद्यालभेद पशुभो वा अहो रात्राणि पशूनेव प्रजातां प्रतिष्ठाङ्गमैत्योषधीभ्यो वेदमालभेद प्रजाकामकोषधयो वा एतम् प्रजायै परिपादम् देयोऽलम् प्रजायै सन् प्रजान्नविन्दत ओषधय खलु वा एतस्यै सूतमभिघ्नन्ति या ेहद्भवत्योषधि एव स्वेन भागधेयेनोपधावति ता एवास्मै स्वाद्योने प्रजाम् प्रजनयन्ति विन्दते प्रजामापो वा ओषधयो सत्पुरुष आप एवास्माः सदः सद्दति तस्मादाहुर्यश्चैवम् वेदयश्च नापस्त्वा वा सदः सद्दतीत्यैन्द्रियसंसूतव श्यामालभेदभूतिकामो जातो वा एष योरम्भोत्ये सम्बोधिर्न प्राप्नोतीन्द्रम् खलु वा एषा सूत्वा वशापवतीन्द्रमेव स्वेन भागधे त्वमिन्द्रमेवालभेदैतत्त्वावतरिन्द्रियगो साक्षादेवेन्द्रियमवरुन्धायीन्द्रात्नम् पुनरत्सृष्टमालभेदया तृतीयात्पुरुषात्सन्नपिच्छिन्मा वा एतस्य सोमपीठाय ब्राह्मणः सन्ना तृतीयात्पुरुषात्सन्नपिपदीन्द्राग्नीस्वेन भागधेयेनोपधावति तावेवास्मै सोमपीठम् प्रयच्छत उपेन गो सोमपीठो नमदे
इन्द्रो भवतीन्द्रियम् वै सोमपीथ इन्द्रियमेव सोमपीथमवृन्धेदाग्नेयो भवत्याग्नेयो मे ब्राह्मणस्वामेव देवता पुनसुन्दनादिपुनरत्सृष्ट भवति पुनरत्सृष्ट इव ह्येतस्य सोमपीथः समृद्धे ब्राह्मणस्पच्छन्दो परमानवेताभिचरन् ब्रह्मणस्पतिमेव स्वेन भागते येनोपधावति तस्मादेवैनमावश्चरिता जगात्युमार्च्छति तो परो भवति क्षुलभविर्वा एषा लक्ष्मी तो भरस्समृद्धेभ्यो योगो वैश्योमत्रमेवास्मै प्रहरति शरमयम् परेष्णात्येवैनम् वैभेदगैत्मा विनत्येवैनम् बृहस्पत्यगोंसति पृष्ठमालभेदक्रामकामो यः कामयेत पृष्ठगोंसमानानागुस्यामिति बृहस्पतिमेव स्वेन भागधे येनोपधावति स एवैनम् पृष्ठगोंसमानानाम् करोति ग्राम्येव भवति सति पृष्ठ भवति वा बृहस्पत्योश्च देवतया समृद्धे पोष्णग्श्याममालभेदान्न कामान्नम् वै पूषा पोषणमेव स्वेन भागधे येनोपधावति स एवास्माहन्नम् प्रयच्छत्यन्नाद एव भवति श्यामो भवत्येतद्वान्नस्य लोपगुणसमृ ृष्टिमारतम् वृष्टिमालभेदान्न कामोऽन्नम् वै मरुत मृत एव स्वेन भागते येनोपधावतिस्मान्नम् प्रयच्छन्दिनाद एव भवति वृष्टिर्भवत्येतत्त्वा अन्नस्य रूपगोसमृद्ध्या इन्द्रमरुणमालभेदेन्द्रियकामहिन्द्रमेव स्वेन भागते येनोपधावतिस एवास्मिन्निन्द्रियम् दधातीन्द्रियाव्येव भवत्यरुणो भ्रूमान् भवत्येतद्वा इन्द्रस्य रूपगोसमृद्ध्ये सावित्रमवद्धस्तमालभेदसनिकामस्य पिता वै प्रसवानामि शेषवितारमेव स्वेन भागते येनोपधावति स एवास्मै शनिम् प्रसुमति दानकामास्मै प्रजाभवन्ति बद्धस्थो भवति सावित्रोश्चेष देवतया समृद्धे वैश्वदेवम् बहुरूपमालभेदान्नकामो वैश्वदेवम् वान्नम् विश्वानेव देवान् स्वेन भागते येनोपधावति स एवास्मान्नम् प्रयच्छन्त्यन्नाद एव भवति बहुरूपो भवति बहुरूपकृष्यन्नकोसमृद्धे वैश्वदेवम् बहुरूपमालभेदक्रामकामो वैश्वदेवा वै स जाता विश्वानेव देवा स्वेन भागजे येनोपधावति एवास्मि स जातान् प्रयच्छन्ति ग्राम्येव भवति बहुरूपो भवति प्राजावत्यन्तो परमालभेदयस्यानाज्ञातमुज्यो गावयेत् प्राजापत्यो वै पुरुष प्रजापति खलु वेदस्य वेदयस्यानाज्ञातमिवत्यो गामयति प्रजापतिमेव स्वेन भागजे येनोपधावति स एवैनम् तस्मात् श्रामान् मुञ्जन्तो परो भवति प्राजापत्यो शेष देवतया समृद्धि शक्तारो वै गायत्रीशाक्षणत्तस्येरसपरापदत्तम् बृहस्पतिरुपाग्रन्थात्साचिदृष्टावशाभवद्योत्तृतीयपरापदत्तम् मित्रावरुणावपागृह्णीतागुंसात्तिरूपावशाभवद्यस्तृतीयः परापदत्तम् विश्वे देवा उपागृह्णन् सापरूपावशापवद्यश्चापदत्सपृथिवीम् ब्राविशत्तम् मैत्रावरुणेन्द्ररूपामानभेदवृष्टिकामो मैत्रम् वाहर्वारुणे रात्रिरात्राभ्याम् खल्वै पर्जन्यावर्षत मित्रावरुणावेव स्वेन भागधे येनोपधावतिस्माहोरात्राभ्याम् पर्जन्यम् वर्षयितश्छन्दसाम् वा एष रसोयत्पशारसैव खल्वै वृष्टिच्छन्दसामेव रसे नरसंवृष्टिमवृन्दे मैत्रावरुणेन्द्ररूपामानभेदप्रजाकामो मैत्रम् वाहर्वारुणे रात्रिरात्राभ्याम् खल्वै प्रजाप्रियायन्दे ेवास्माहोरात्राभ्याम् प्रजाम् प्रजनयतश्छन्दसाम् वा एषरसोयद्दशारसैव खलु वै प्रजाच्छन्दसामेव रसेन्दसम्प्रजामवृन्धे वैश्वदेवीम् बहुरूपामालभेदान्न कामो वैश्वदेवम् वा अन्नम् विश्वानेव देवान् स्वेन भागधे येनोपधावति त एवास्मान्नम् प्रयच्छन्दन्नाद एव भवति छन्दसाम् वा एषरसोयद्दशारसैव खलु वा अन्नम् छन्दसामेव रसेन समन्नमवृन्धे वैश्वदेवीम् बहुरूपामालभेदक्रामकामो वैश्वदेवा विश्वानेव देवान् स्वेन भागधे येनोपधावति त एवास्मै सुजातान् प्रयच्छन्ति ग्राम्येव भवति छन्दसाम् वा एषरसोयप्रसारथैवन्दसामेव रसेनवृन्धे बारहस्पत्यमक्षरसमालभेद ब्रह्मवर्चसकामो बृहस्पतिमेव स्वेन भागधे येनोपधावति स एवास्मि ब्रह्मवर्चसन्दधादि ब्रह्मवर्चस्येव भवति शम्बा एष
दुक्षावशैव खलु वै ब्रह्मवर्त्रसंवशेनैव वशं ब्रह्मवर्त्रसमवरुन्धे रौद्रैः रोहिणीमालभेदाभिदरं रुद्रमेवस्वेन भागधेयेनोपधावति तस्मा एवैनमावृच्छति ताजगात्यमाच्छति रोहिणी भवति रौद्री एषा देवतयास्मुद्भिस्थ्यो योगोभवैस्थ्यावज्रमेवास्मै प्रहरति शरमयं वरेष्वणात्येवैनं वै वेदगलिमाभिरत्येवैनम् तस्मै देवाः प्रायश्चित्तमयि छन्दस्मा एतागुं सौरीगु श्वेतां वशामालभन्ततैव ब्रह्मवर्त्रसकामस्यात्तस्मा एतागुं सौरीगु श्वेतां वशामालभेतामुभेवादित्यग्स्वेन भागधेयेनोपधावति स एवास्मिन् ब्रह्मवर्चसं ददाति ब्रह्मवर्चस्येव भवति भैरवो योगो भवत्यसौ वा आदित्यो यतो जायत ततोऽभिलिङ्गोऽपतिष्ठत्सयोऽन्येव ब्रह्मवर्चसमवरुन्धे ब्राह्मणस्पत्या ेदाभिचरणवारुणं दशकपालं पुरस्तान्नगपवेतरुणेनैव प्रादुर्यं ग्राहयित्वा ब्रह्मणा स्तृणदेव ब्रह्मणोरोपणमनुरुद्धेष्ठ्योयोगोभवतिरज्रवैष्ठ्योवज्रमेवास्मै प्रहरति शर्मै शृणात्येवैनं वै भेदगयित्वाभिनत्येवैनं वैष्णवं वामनमारभेदयज्ञानापनमेद्विष्णुर्वै यज्ञाविष्णमेव स्वेन भागधेयेनोपधावति स एवास्मै यज्ञं रेच्छत्रुवेनं यज्ञानमति वामनो भवति वैष्णव एष देवतया समुद्रेष्ट्रम्भलवमालभेदपशुरामस्पष्टा वै पशूनां मिथुनानां प्रजनयिता त्वष्टारमेव स्वेन भागधेयेनोपधावति स एवास्मै पशून् मिथुनान् प्रजनयति प्रियाहि वा एतस्मिन्नशवः प्रविष्टाधेशुमांसनुबलवः साक्षादेव प्रियां पशूनवृन्दे मैत्रज्ञश्वेतमालभेदसङ्ग्रामे संयत्ते समयकामो मित्रमेव स्वेन भागधेयेनोपधावति स एवैनं मित्रेण सन्नयति विशालो भवति व्यवसायेत्येवैनं राजापत्यं कृष्णमालभेदवृष्टिकामः प्रजापतिर्वै वृष्ट्या ईशे प्रजापतिमेव स्वेन भागधेयेनोपधावति स एवास्मिन् पर्जन्यं वर्षयति कृष्णा भवत्येतद्वै वृष्ट्यै रूपको रूपेणैव वृष्टिमवृन्धे शबलो भवति विद्युतमेवास्मै जनयित्वा वर्षयत्यवा शृङ्गो भवति वृष्टिमेवास्मै यच्छति वर्णगोसुषवानमन्नाद्यन्नोपानमत्स एतां वारुणीं कृष्णां पश्याम पश्यत्तागस्वायै देवताया आलभ तदतो वैतमन्नाद्यमपानमध्यमलमन्नाद्याय सन्तमन्नाद्यन्नोपनमेत्स एतां वारुणीं कृष्णां पश्यामालभेदवर्णमेव स्वेन भागधेयेनोपधावति स एवास्मान्नं प्रयच्छत्यन्नाद एव भवति कृष्णा भवति वारुणी एषा देवतया समृद्धे मैत्रज्ञश्वेतमालभेदवारुणं कृष्णमपाञ्चौषधीनाञ्च सन्ध्यावन्न कामो मैत्री वा ओषधयो वारुणीरापोपाञ्च खलु वा ओषधीनाञ्चरसमुपजीवामो मित्रावरुणावेवस्वेन भागधेयेनोपधावति कावेवास्मान्नं प्रेच्छतोऽन्नादयेवपाञ्चौषधीनाञ्च सन्धावारभदोभयस्यावृद्धे विशाखो योगो भवति मैत्रज्ञश्वेतमालभेदवारुणं कृष्णं योगामया वीयन् मैत्रो भवति मित्रेणैवास्मै वरुणवारुणः साक्षादेवैनं वरुणभाषा ेता सुर्भवति देवत्येव देवा वै पुष्टिन्नाविन्दन्तां मिथुने पश्यन्तस्यान्न समराधयन्ताश्विना वप्रोतामावयोर्वा एषा वै तस्यां वदत्तमिति साश्विनो रेवा भवत्यपि पुष्टिकां स्यात्स एतामाश्विनीं जमीं वशामालभेदाश्विनावेव स्वेन भागधेयेनोपधावति तावेवास्मिन् पुष्टिं दत्तः पुष्यति प्रजया पशुभिः अश्विनं धूम्रलामालभेदयो दुर्ब्राह्मणः सोमं विभाजेदश्विनो वै देवा नाम सोमपावा सान्दोश्चा सोमभेदं प्राप्नुतामश्विना वेदस्य देवतायो दुर्ब्राह्मणः सोमं विभासत्यश्विना वेवस्वेन भागधेयेनावधावेवास्मै सोमभेदं प्रयच्छत उपैनगो सोमभेदोऽनुमति यत् सोम्रो भवति सोम्रमाणमेवास्मादुपहन्तिर्लामो भवति मृत एवास्मिन् तेजो ददाति वायव्यङ्गो मृगमालभेदयमजग्निवागुं समभिषसिं ग्निवागुंसमभिषगुंसन्ति वायुर्वै देवानां पवित्रं वायुमेव स्वेन भागधेयेनोपधावति स एवैनं भवेति पराजीवाय तस्मै व्युच्छन्ते व्युच्छति तमः पाप्मानं प्रविशुयस्याश्विने शिष्यमाने सूर्यो नाविर्भवति सौर्यं बहुरूपमालभेतामेवादित्यग्स्वेन भागधे येनोपधावति स एवास्मात्तमः पात्मानुपदन्ति प्रदीच्यस्मै व्युच्छन्ते व्युच्छत्यपतमः पात्मानगुंहते इन्द्रो विश्वदस्परेन्द्रन्नरो मरुतो युद्धवो दिवो यावश्यर्मा हरेष्विन्द्रगुंसुहवगुंहवामहे गुंहोमचगुंसुकृतन्दैर्यञ्जम्
अग्निम् मित्रम् वरुणगुम् सातये भगन्द्या वा पृथिवी मरुतस्वस्तये ममत्व नः परित्मा वसुरः ममत्ववाचो अपामृषण्वा सुशीलमिन्द्रापर्वता युवन्नश्चन्मा विश्वे परिवस्यन्तु देवाः प्रिया भो नाम हुवे दुराणाम् आयत्रपन्मरुतो वावशानाः श्रीसेकम् भानुभिः सम्यमिक्षरे ते रश्मिभिस्तर्पभिः सुखादयः एवाशीमन्त इष्मिनोऽभिरवो विद्ये प्रियस्य मारुतस्य धाम्नः अग्निः प्रथमो वसुभिर्नाव्यात् सोमो रुद्रेभिरभिरक्षदुत्मनाः इन्द्रामृद्भिरुद्रात्मादित्येन्मावरुणस्वगुंसिषातु सन्नो देवो वसुभिरग्निस्वगुं सोमस्तनोभिर्त्रियामि समिन्द्रोर्समादित्येन्मावरुणोऽधिज्ञपद यथादित्या वसुभिः सम्भोवर्मृद्भिरुद्रास्समजानुभावि देवात्रिणामन्नरुणेवाना विश्वे देवाः समनसो भवन्तु कुत्राचित्यस्य समतो रण्वानरो नृषदने अर्हन्तश्चित्यमिन्धरे सञ्जनयन्ति जन्तवः संयतिशोभनामहेतुमहव्यामानुषाणाम् तद्युम्नस्य शवसादस्य अश्विमादरे यज्ञो देवानाम् प्रत्येत सुम्नमादित्या सोभवतामृयन्तः आवोराजीसमुदर्गोत्यादिभोवित्तरासद शुचिरवः सूयव सादब्धोपक्षेतवृद्धमया स्वीरः न युष्टम् सञ्जन्यतोनदूराद्य आदित्यानाम् भवति प्रणेतो नारेन्द्र आदित्या सौजगत्स्था देवा विश्वस्य भुवनस्य गोपाः एक्षमाणाश्चीमानारुणानि विश्वभूमेर्धारेन्द्रेगोरुदुर्योन्द्रेण व्रता विदधे अन्तरेषाम् तेनादित्यामयि भोमहित्वन्तदर्यमवर्णमित्रजारो क्षत्रियागुमवादित्यादिशामये स्मृतीकागुमभिष्टये दक्षिणा विचिकितेन सव्यान प्राचीनमादित्यानोदपश्चाद्यादित्यो धीर्यादिद्युष्मानीतो अभयम् ज्योतिरस्याम् आदित्यानामवसानूतनेन स क्षेमै शर्मणा शन्दमेन अनागास्तेदास इमम् यज्ञम् दुःश्रोषमाणाः त्वम् मे वर्णश्रुधी अवमद्या च मृया पामस्विराजके तत्त्वायामि ब्रह्मणा मन्दमानस्तदाशास्ते यजमानाभिद्भिः हेणमानो वरुणेह बोध्यरुसगुं समान आयुः प्रमोषी इति द्वितीयकाण्डे प्रथमः प्रश्नः समाप्तः।